श्रीमद्भागवतम् ऐन्दवद् स्कन्दं 19वद् अध्यायम्। अथ एकोनविंशोऽध्यायः। श्रीशुक उवाच। किं पुरुषे वर्षे भगवन्तम् आदिपुरुषं लक्ष्मणाग्रजं सीताभिरामं रामं तच्चरणसन्निकर्षाभिरतः परमभागवतो हनुमान् सह किं पुरुषैः अविरत भक्तिरूपास्ते। आर्ष्टिशेनेन सह गन्धर्वैः अनुगीयमानां परमकल्याणीं भर्तृ भगवद्गतां समपशृणोति स्वयं चेदं गायति। ॐ नमो भगवते उत्तमश्लोकाय नमः आर्यलक्षणशीलव्रताय नमः उपशिक्षितात्मन उपासितलोकाय नमः साधुवादनिकषणाय नमो ब्रह्मण्यदेवाय महापुरुषाय महाराजाय नमः इति। यद्यद्विशुद्धानुभवमात्रमेकं स्वतेजसाध्वस्तगुणव्यवस्थम् प्रत्यक्प्रशान्तं सुधियोपलम्बनं ह्यनामरूपं निरहं प्रबध्ये। मर्त्यावतारस्विहमर्त्यशिक्षणं रक्षोभदायैव न केवलं विभोः। कुतोऽन्यथा स्याद्रमतस्व आत्मनः सीताकृतानि व्यसनानीश्वरस्य। न वै स आत्मा आत्मवतां सुहृत्तमः सक्तस्त्रिलोक्यां भगवान् वासुदेवः। न श्रीकृतं कश्मलम् अश्नुवीत न लक्ष्मणं चापि विहातुमर्हति। न जन्मनूनं महतो न सौभगं न वाङ् न बुद्धिः नाकृतिस्तोषहेतुः। धैर्यद्विष्टुष्टानपि नो वनौकशः चकार सख्ये बत लक्ष्मणाग्रजः। सुरो वाप्यत वानरो नरः सर्वात्माय सुकृतज्ञमुत्तमम्। भजेत रामं मनुजाकृतिं हरिं य उत्तराननयत् कोसलान्दिवमिति। भारतेऽपि वर्षे भगवान् नरनारायणाख्य आकल्पान्तम् उपशिद्धर्म ज्ञान वैराग्य ऐश्वर्योपशमो परमात्मा उपलम्बनम् अनुग्रह आत्मवधम् अनुकम्पया तपोव्यक्त गतिश्चरति। तं भगवान् नारदो वर्णाश्रमवधिभिर्भारतिभिः प्रजाभिः भगवत्प्रोक्ताभ्यां सांख्ययोगाभ्यां भगवदनुभावोपवर्णनं सावर्णरूपे तेक्ष्यमाणः परमभक्तिभावेनोपसरति इदं चाभिगृह्णाति। ॐ नमो भगवते उपशमशीलाय भरदानात्म्याय नमो किञ्चनवित्ताय ऋषिऋषभाय नरनारायणाय परमहंस परमगुरवे आत्मा रामाधिपतये नमो नमः इति। गायति चेदं कर्ता स सर्गादिषु यो न बध्यते न हन्यते देहगतोऽपि दैहिकैः। द्रष्टुर्न दृग्यस्य गुणैर्विदुष्यते तस्मै नमो असक्तविविक्तसाक्षिणे। इदं हि योगेश्वर योगनैपुणं हिरण्यगर्भो भगवान् जगादयत्। यदन्तकाले त्वयि निर्गुणे मनो भक्त्या तदितोऽजितदुष्कलेवरः। यदेहि कामोष्मिक कामलम्पटः सुतेषु धारेषु धनेषु चिन्तयन्। शङ्केत विद्वान् कुकलेवराध्ययात् यस्तस्य यत्न श्रम एव केवलम्। तन्न प्रभो त्वं कुकलेवरार्पितां त्वन्मायया अहं ममधाम् अधोक्षज। भिन्ध्यामयेनाशु वयं सुदुर्भिधां विदेहि योगं त्वयि न स्वभावमिति। भारते अप्यस्मिन् वर्षे सरिच्छैलाः सन्ति बहवो मलयो मङ्गलप्रस्थो मैनाकः त्रिकूट ऋषभः कूटकः कोल्लकः हस्यो देवगिरि ऋष्यमुखः श्रीशैलो
वेङ्कटो महेन्द्रो वारिधारो विन्ध्यः सुक्तिमान् ऋषिगिरिः पारियात्रो द्रोणश्चित्रकूटो गोवर्धनो रैवतकः ककुबो नीलो गोकामुक इन्द्रकीलः कामगिरिरिति चान्ये च शतसहस्रश शैलास्तेषां निदम्बप्रभवा नदा नद्यश सन्त्यसङ्ज्ञाताः एतासामपो भारत्य प्रजानामभिरेव पुनन्तिनाम् आत्मना चोपस्पृशन्ति चन्द्रवसा ताम्रपर्णी अवटोदा कृतमाला वैहायसी कावेरी वेणी पयस्विनी शर्करावर्ता तुङ्गभद्रा कृष्णा वेण्या भीमरती गोदावरी निर्विन्द्या पयोष्णी तापी रेवा सुरसा नर्मदा शर्मन्वती सिन्धुरन्दशोणशनदो महानदी वेदस्मृतिः ऋषिकुल्या त्रिसामा कौशिकी मन्दाकिनी यमुना सरस्वती दृक्षद्वती गोमती सरयू रोदस्वती सप्तवती सुषोमा शततृश्चन्द्रभागाः मरुद्वृधा वितस्ता असिग्नि विश्वेति महानद्यः अस्मिन्नेव वर्षे पुरुषैर्लब्धजन्मभिः शुक्लोहितकृष्णवर्णेन स्वरब्धेन कर्मणा देव्या मानुष नारकगतयो बह्व्यय आत्मन आनुपूर्व्येन सर्वा एव सर्वेषां विधीयन्ते यथा वर्णविधानम् अपवर्गश्चापि भवति हि योऽसो भगवति सर्वभूतात्मनि अनात्म्ये अनिरुक्ते अनिलयने परमात्मनि वासुदेवे अनन्यनिमित्तभक्तियोगलक्षणो नागति निमित्ता विद्याग्रन्थिरन्त न द्वारणे यथा हि महापुरुष पुरुषप्रसङ्गः एतदेव हि देवा गायन्ति अहो अमीषां किमकारि शोभनं प्रसन्न येषां स्विधुतस्वयं हरिः ये जन्मलब्धं ऋषभारतजिरे मुकुन्दसेवोपैकं स्पृहाहीनः किं दुष्करैर्न क्रतुभिष्टभो व्रतैः दानादिभिर्वा द्युजयेन फल्गुना न यत्र नारायणपादपङ्कज स्मृतिप्रमुष्टादिशयेन्द्रियोत्सवात् कल्पायुषां स्थानजयात् पुनर्भवात् क्षणायुषां भारतभूजयो वरम् अनेन मर्त्येन कृतं मनस्विनः सम्यस्य संयान्त्यभयं पदं हरेः न यत्र वैकुण्ठकथा सुधाभगा न साधवो भागवतास्तदाश्रयाः न यत्र यज्ञे शमकामहोत्सवाः सुरेशलोकोऽपि न वै सेव्यताम् प्राप्तान् रुजातिं विहये च जन्तवो ज्ञानक्रियाद्रव्यकलापसम्भृताम् न वैयतेरन्न पुनर्भवायते भूयो वनौका इव यान्ति बन्धनम् यै श्रद्धया बर्हिषि भागशो हविर्निरुक्तमिष्टं विधिमन्त्रवस्तुतः एकपृथङ् नाम बिराहुतो मुग्धा गृह्णादिपूर्ण स्वयमाशिषां प्रभुः सत्यं दिशत्यर्थितमर्थितो नृणां नैवर्थदो यत् पुनरद्धितो यतः स्वयं विदत्ते भजतामनिच्छताम् इच्छाभिधानं निजपादपल्लवम् यद्यत्र न स्वर्गसुखावशेषितं स्विष्टस्य शुक्तस्य कृतस्य शोभनम् तेन जनाभे स्मृतिमज्जन्म न स्याद् वर्षे हरित्यद्भजतां शं तनोति श्रीशुक उवाच जम्बुद्वीपस्य च राजन्नो उपद्वीपानष्टो हैक उपदिशन्ति सगरात्मजैर् अश्वान्वेषण इमां महिं परितो निखनद्भिरूपकल्पितान्
तद्यथा स्वर्णप्रसदश चन्द्रशुक्ल आवर्तनो रमणको मन्दरहरिणः पाञ्चजन्यः सिंहलो लङ्घेति। एवं तव भारतोत्तम जम्बूद्वीपवर्षविभागो यथोपदेशम् उपवर्णित इति। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे जम्बूद्वीपवर्णनं नाम 19विंशोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।